ರಾಮ ಕುಣಿದು ಬರಬೇಕು, ನಾಣಿ ಕುಣಿದು ಬರಬೇಕು, ಜಾನು ಕುಣಿದು ಬರಬೇಕು. औषधं जगदस्ते सत्य धर्म पराक्रमः भूतभव्य भवन्नाथ पावनो न प्रभुः युगादिवद्युगावत्तो नैकमायो महाशनः हरिश्चोदहस्रविदमन्तरिते विश्वादिविश्वेश्वरः अनुकूलस्य पद्मी दर्शनः पद्मगद्धश्चर्य महात्मा महात्मोनिष्ठपुष्टिभक्षणः रामो विरामो विरतो मार्गो नयोनयोनयः धीरशक्तिमतां श्रेष्ठो धर्मो धर्मविरुक्तमः वैकुण्ठपुरुषप्राणप्राणदप्राणप्सुतुः हिरण्यगम् सर्वदर्शी विमुक्तात्मा सर्वज्ञानमुत्तमम् मनोहरोऽपि तत्रोधो वीरबाहुर्निवारणः स्वापनस्वरशोऽव्यापी नैकात्मा नैककर्मकृति वत्सरो वत्सरो वक्तीरत्नरथो धनेश्वरः धर्मकृद्धर्मकृद्धर्मी गुरुः अम्भोनिधिरनन्तात्मा महोदधिशयं ततः अल्पमहार्गस्वाधाव्यो गिरमित्रप्रमोदः आनन्दः कृपामादामदत्तामनिर्वाणं देशजं विदति
सन्न्यासवृक्षमज्जान्तो निष्परायणम् शुभां गच्छान्ति दत्तापुरुषेश्वरः विविधात्मा तत्संशयः शरीरः सर्वदश्चक्षुरहि गच्छाश्वतः वसुमना हरिः सप्तति तत्परायणः सूरसेनो यदिश्रेष्ठसन्निवासस्त्रियामुनः भूतावासो वासुक्यं यत्तत्परमनुत्तमम् लोकबन्धुर्योधनाथो माधवोक्तवत्सलः वर्णो हेमाङ्गो वराङ्गश्चन्द्रमाङ्गती क्षीरहारिजमश्रून्यो भृता शीलसहस्रः अमान्यो मान्यो लोकस्वामी त्रिलोकधिः सुमेधामेधोधं यत्सत्यं विभाधराधरः तेनो विदोधिधरः सर्वशस्त्रभृताम्बरः विग्रहो नित्यो नैकत्रिको जलार्दजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्भुजश्चतुर्पतिः चतुरात्मा चतुर्भावश्चतुर्देवदेकपाः समावत्तो निवृत्तात्मा दुर्जयो दुरविक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुराविभवः महासतो महादत्तो महाभूतो महानिधिः पूर्वसुन्दरसुन्दरपर्जन्यपावनो निलः अमृताशोमृतवपुष्पर्वयः सुलभस्फुटदत्सिद्धशत्रुजिद्धकृतापनः यत्रोधोदुम्बरोष्टतच्चामूलान्ध्रैषूदनः सहस्राक्षिसप्तैधासप्तवाहनः अमूर्तिरनघोषिष्यो भयभृद्भयनाशनः अनुबृहत्सद्भूरो गुणनिर्गुणो अभिदत्तविदत्ताश्चप्राप्तं शोभं प्रवर्धनः आरभिष्टयोगी योगी सर्वकामदः आश्रमश्रमः